नमो नमः। अद्य वयं पञ्चमस्य पाठस्य प्रथमं भागं पठामः। अस्मिन् पाठे वयं कण्टके नैव कण्टकम् इति विषयं पठामः। अधुना अस्य पाठस्य परिचयं कण्टके नैव कण्टकम् इति कथा मध्यप्रदेशस्य डिण्डोरी जनपदस्य प्रधानसमुदायस्य मध्ये प्रचलिता काचित् लोककथा वर्तते। इयं कथा पञ्चतन्त्रशैल्या विरचिता अस्ति। अस्यां कथायां स्पष्टीकृतं वर्तते यत् सङ्कटे आगते सति कथं चातुर्येण तस्य परिहारः कर्तुं शक्यते। एवं च यथा व्यवहारं करोति तेन सह तथैव व्यवहारः करणीयः। अधुना पाठस्य वाचनम्। आसीत् कश्चित् चञ्चलो नाम व्याधः पक्षी मृगादिग्रहणेन सह स्वीयां जीविकां निर्वाहयति स्म। एकदा सः वने जालं विस्तीर्य गृहम् आगतवान्। अन्यस्मिन् दिवसे प्रातःकाले यदा चञ्चलः वनं गतवान् तदा सः दृष्टवान् यत् तेन विस्तारिते जाले दौर्भाग्यात् एकः व्याघ्रः बद्धः आसीत्। स अचिन्तयत् व्याघ्रः मां खादिष्यति, अतएव पलायनं करणीयम्। व्याघ्रः निवेदयत्, भो मानव, कल्याणं भवतु ते। यदि त्वं मां मोचयसि तर्हि अहं त्वां न हनिष्यामि। तदा सः व्याधः व्याघ्रं जालात् बहिः निस्सारयत्। व्याघ्रः क्लान्तः आसीत्। स अवदत्, बुभुक्षितो अस्मि, इदानीम् अहं त्वां खादिष्यामि। चञ्चलः उक्तवान्, अहं त्वत्कृते धर्मम् आचरितवान्, त्वया मिथ्या भणितं। त्वं मां खादितुमिच्छसि? व्याघ्रः अवदत्, अरे मूर्ख, क्षुधार्ताय किमपि अकार्यं न भवति, सर्वः स्वार्थः समीहते। चञ्चलः नदीजलम् अपृच्छत्। नदीजलम् अवदत्, एवमेव भवति। जनाः मयि स्नानं कुर्वन्ति, वस्त्राणि प्रक्षालयन्ति, तथा च मलमूत्रादिकं विसृज्य निवर्तन्ते। वस्तुतः सर्वः स्वार्थं समीहते। चञ्चलः वृक्षम् उपगम्य अपृच्छत्। वृक्षः अवदत्, मानवः अस्माकं छायायां विरमन्ति, अस्माकं फलानि खादन्ति, पुनः कुठारे प्रहृत्य अस्मभ्यं सर्वदा कष्टं ददाति, यत् कुत्रापि छेदनं कुर्वन्ति। सर्वः स्वार्थं समीहते। तब समीपे एका लोमशिका बद्रीगुल्मानां पृष्ठे लीना एतां वार्तां शृणोति स्म। सा सहसा चञ्चलम् उपसृत्य कथयति, का वार्ता, माम् अपि विज्ञापय। स अवदत्, माद्रि, स्वसः अवसरे त्वं समागतवती, मया अस्य व्याघ्रस्य प्राणः रक्षितः, परम् एषा माम् एव खादितुम् इच्छति। तदनन्तरं सः लोमशिकायै निखिलां कथां निवेदयत्। लोमशिका चञ्चलम् अकथयत्, बाढं त्वं जालं प्रसार्य। पुनः सः व्याघ्रम् अवदत्, केन प्रकारेण त्वम् एतस्मिन् जाले बद्धः इति अहं प्रत्यक्षं द्रष्टुम् इच्छामि। व्याघ्रः तद्वृत्तान्तं प्रदर्शयितुं तस्मिन् जाले प्राविशत्। लोमशिका पुनः कथयत्, सम्प्रति पुनः पुनः कूर्दनं कृत्वा दर्शयत्। सः तथैव समाचरत्। अनारतं कूर्दनेन
सः श्रान्ता अभवत्। जाले बद्धा व्याघ्रः क्लान्ता सन् निस्सहायो भूत्वा तत्र अपतत्। प्राणभिक्षाम् इव च अयाचत। लोमशिका व्याघ्रम् अवदत्, सत्या सत्यं त्वया भणितं सर्वः स्वार्थं समीहते। अधुना पाठस्य विवरणम्। शीर्षकं पश्यन्तु। कण्टकेनैव कण्टकम्। अस्यां कथायां सिंहः यथा विश्वासघातं करोति, अन्ते लोमशिका अपि तथैव करोति। शठे शाठ्यं समाचरेत् इति प्रसिद्ध उक्ति अपि वर्तते। कंटकेन एव कंटकम, कांटे को कांटा ही निकाल सकता है। दुष्ट के साथ दुष्टता का व्यवहार करना चाहिए, ऐसा अभिप्राय है। आसीत कश्चित् चंचलो नाम व्याधः। हिंदी अर्थ, कोई चंचल नाम का शिकारी था। कश्चित् चंचलः नाम व्याधः आसीत्। चंचल इति आकारात् पुल्लिंग शब्द प्रथमा विभक्ति एकवचनम् अस्ति। नाम इत्यत्र नामन इति नकारात् नपुंसकलिंग शब्द प्रथमा विभक्ति एकवचनम् अस्ति। व्याधः इत्युक्ते आखेटकः शिकारी। आसीत् इति अस्मिन् क्रियापदे आसीत् इति अस् क्रियापदे धातु लङ्लकार प्रथम पुरुष एकवचनं वर्तते। भावार्थ, आसीत् अर्थात् अभवत्। कः आसीत्? कश्चित् व्याधः आसीत्। किं नाम व्याधः आसीत्? चंचलः नाम व्याधः आसीत्। पक्षी मृगादि ग्रहणेन सह स्वीयां जीविकां निर्वहयन्ति स्म। सः चंचलः नाम व्याधः स्वीकीयं जीवनं निर्वाहं वन्यपक्षिणां पशूनां च ग्रहणेन करोति स्म। अर्थात पक्षी मृगों आदि का पक्षी पशु आदि का शिकार करके वह अपने जीवन का निर्वहन करता था। अर्थात चंचल अपने जीवन का निर्वहन पक्षी पशुओं के शिकार आदि से करता था। सः इत्यत्र तदिति दकारान्त सर्वनाम शब्द पुल्लिंग प्रथमा विभक्ति एकवचनम् अस्ति। स्वीयाम् इत्यत्र स्वीया इति अकारान्त स्त्रीलिंग शब्दः द्वितीया विभक्ति एकवचनम्। जीविकाम् इत्यत्र जीविका इति आकारान्त स्त्रीलिंग शब्द द्वितीया विभक्ति एकवचनम्। आजीविकाम् इत्यर्थः। पक्षी मृगादीनाम् इत्यत्र इकारान्त पुल्लिंग शब्द षष्ठी विभक्ति बहुवचनम् इत्युक्ते वन्यपक्षिणां पशूनां। निर्वाहयति इति अस्मिन् क्रियापदे निरुपसर्ग बहु इति धातु णिश् प्रत्यय लट् प्रथम पुरुष एकवचनं च वर्तते। निर्वाहं करोति इत्यर्थः। स्म इति भूतकाल बोधार्थकम्। कः निर्वाहयति स्म? व्याधः निर्वाहयति स्म। व्याधः कां निर्वाहयति स्म? व्याधः जीविकां निर्वाहयति स्म। व्याधः कीदृशीं जीविकां निर्वाहयति स्म? व्याधः स्वीयां जीविकां निर्वाहयति स्म। स स्वीयां जीविकां कथं निर्वाहयति स्म? स स्वीयां जीविकां पक्षिमृगादीनां ग्रहणेन निर्वाहयति स्म। अन्यस्मिन् दिवसे प्रातःकाले यदा चञ्चलं वनं गतवान् तदा सः दृष्टवान् यत् तेन विस्तारिते जाले दौर्भाग्यात् एकः व्याघ्रः बद्धः आसीत्। अग्रिमदिने प्रातःकाले यदा चञ्चला वनम् अगच्छत् तदा सः अपश्यत् यत् तेन विस्तारिते जाले एकः व्याघ्रः दौर्भाग्यवशात् निबद्धः आसीत्। हिंदी अर्थ, दूसरे दिन सुबह में जब चंचल वन को गया तब वह देखा कि उसके द्वारा फैलाए गए जाल में दुर्भाग्य से एक बाघ फंस गया था। अन्यस्मिन् इति आकारान् सर्वनाम शब्द पुल्लिंग सप्तमी विभक्ति एकवचनम् अस्ति। दिवसे इत्यत्र दिवस इति आकारान् पुल्लिंग शब्द सप्तमी विभक्ति एकवचनम् अस्ति। दिने इत्यर्थः प्रातः काले प्रभात समये। प्रातः इति अव्ययपदं प्रभातं। काले इत्यत्र काल इति आकारान् पुल्लिंग शब्द सप्तमी विभक्ति एकवचनम्। समये इत्यर्थः यदा इति कालबोधक अव्ययम्। प्रातः काले इति कालबोधक अव्ययम्। वनम इत्यत्र वन इति आकारान् नपुंसकलिंग शब्द द्वितीया विभक्ति एकवचनम् अस्ति। इत्युक्ते अरण्यम्। गतवान् इति अस्मिन् क्रियापदे गम धातु त्वतु प्रत्ययः पुल्लिंग प्रथमा विभक्ति एकवचनम् अस्ति। दृष्टवान् इति दृष् धातोः त्वतु प्रत्ययः पुल्लिंगं प्रथमा विभक्ति एकवचनम् अस्ति।
यत् इति अव्ययपदम् अर्थात किम की। तेन इत्यत्र तद इति दकारांत सर्वनाम शब्द पुल्लिंग तृतीया विभक्ति एकवचनम अर्थात चंचलेन। विस्तारिते इत्यत्र विस्तारित इति आकारांत पुल्लिंग शब्द सप्तमी विभक्ति एकवचनम प्रसारिते इत्यर्थः। जाले इत्यत्र जाल इति आकारांत नपुंसकलिंग शब्द सप्तमी विभक्ति एकवचनम अस्ति पाशे इत्यर्थः। दौर्भाग्यात् इत्यत्र दौर्भाग्य इति आकारांत नपुंसकलिंग पंचमी विभक्ति एकवचनम अस्ति। व्याघ्र इति अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम अस्ति सिंह इत्यर्थः। बद्ध इत्यत्र बद्ध इति अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम अर्थात निबद्ध। आसीत् इति अस्धातो लङ् लकार प्रथम पुरुषे एकवचनम अस्ति। कः गतवान् चञ्चलः गतवान्। कदा गतवान् प्रातः काले। कुत्र गतवान् वनं। कस्मिन् दिने गतवान् अन्यस्मिन् दिने। कः दृष्टवान् स अर्थात चंचल व्याघ्रं दृष्टवान्। व्याघ्र कीदृशः आसीत् व्याघ्र बद्धः आसीत्। कस्मिन् बद्धः आसीत् व्याघ्र जाले बद्धः आसीत्। कीदृशः जाले बद्धः आसीत् विस्तारिते जाले बद्धः आसीत्। केन विस्तारिते जाले बद्धः आसीत् चंचलेन विस्तारिते जाले बद्धः आसीत्। कस्मात् व्याघ्र चंचलेन विस्तारिते जाले बद्धः आसीत् दौर्भाग्यवशात् व्याघ्र चंचलेन विस्तारिते जाले बद्धः जाता। इति पंचम पाठस्य प्रथमा भागः। पाठस्य अग्रिमे भागे पुनः मिलामः। धन्यवादः।